श्री सिद्धकुञ्जिका स्तोत्रम्। श्री शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भोच्चाटनादिकं पाठमात्रेण संसिध्येत कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ज्वल हं शं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुस्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च येकारी वरदायिनी विच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूर्जटे पत्नी वां वीं वुं वागीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं शं वीं दुं ऐं वीं हं शं धीजाग्रं तोटय तोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भोच्चाटनादिकं पाठमात्रेण संसिध्येत कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ज्वल हं शं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुस्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च येकारी वरदायिनी। विच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूर्जटे पत्नी वां वीं वुं वागीश्वरी। क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै जं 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 जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं शं धीजाग्रं तोटय तोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भोच्चाटनादिकं पाठमात्रेण संसिध्येत कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्यै ज्वल हं शं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी। नमः कैटभहारिण्यै नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुस्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च येकारी वरदायिनी। विच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूर्जटे पत्नी वां वीं वुं वागीश्वरी। क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै जं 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 जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं शं धीजाग्रं तोटय तोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्री शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भोच्चाटनादिकं पाठमात्रेण संसिध्येत कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ज्वल हंसं लंसं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी। नमः कैटभहारिण्यै नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुस्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च येकारी वरदायिनी। विच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूर्जटे पत्नी वां वीं वुं वागीश्वरी। क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै जं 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 जम्भनादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं शं वीं दुं ऐं वीं हं शं धीजाग्रं तोटय तोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा। सां सीं सूं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। श्रीशिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भोच्चाटनादिकं पाठमात्रेण संसिध्येत कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ॐ ग्लौं हुं क्लीं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्यै। ज्वल हंसं लंसं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी। नमः कैटभहारिण्यै नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुस्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च येकारी वरदायिनी। विच्ये चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूर्जटे पत्नी वां वीं वुं वागीश्वरी। क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अङ्कं चं टं तं पं यं शं वीं दुं ऐं वीं हं शं धीजाग्रं तोटय तोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा।